सूर्यकवचं स्तोत्रम् याज्ञवल्क्य। घृणीर्मे शीर्षकं पातु सूर्यः पातु ललाटकम् आदित्यः पातु नेत्रे द्वे श्रोते पातु दिवाकरः नासिकां च त्रयी पातु पातु गण्डस्थले रविः पातुत्तरष्टमुष्णांशुर्धरोष्ठमहर्पतिः दन्तान् पातु जगच्चक्षुः जिह्वां पातु विभावसुः वक्त्रं पातु सहस्रांशुः चिबुकं पातु शङ्करः पार्श्वे पातु पतङ्गच्छ पृष्ठं पातु प्रभाकरः कुक्ष्मीं दिनमणिः पातु मध्यं पातु प्रजेश्वरः पात्वंशुमालिनाभिं मे कटिं पात्वमराग्रणिः उरु पातु ग्रहपतिः जानुनी पातु सर्वगः जङ्घे धामनिधिः पातु गुल्फो पातु प्रभाकरः मार्ताण्डः पातु पादौ मे पातु मित्रोऽखिलं वपुः फलश्रुतिः इदमादित्यनामाख्यं कवचं धारयेत् सुधिः सदीर्घायुः सदा भोगी स्थिरः सम्पद्विजायते धर्मसञ्चारिणो लोके त्रयी श्रीसूर्यवर्मणा आवृतं पुरुषं द्रष्टुमशक्ता भयविह्वलाः मित्रयन्तोद्भवन्तस्तं तिरस्कर्तुं तदक्षमं विरोधिनस्तु सर्वत्र तदाचरणतत्परः दारिद्र्यं चैव दौर्भाग्यं मारकस्तीह दह्यते सूर्यति सुरुराजेति मित्रेति सुमना स्मरन् पुमान्न प्राप्नुयाद्दुःखं शाश्वतं सुखमश्नुते सर्वोन्नतगुणाधारं सूर्यनाशु प्रकल्पितं कवचं धारयेद्यस्तु तस्य स्यादखिलं वशम् सदा गदाधरस्यापि छेतुं किं च तदक्षयं तस्य हस्ते च सर्वापि सिद्धिः प्रत्ययदायिनिः सुखस्वपे यदा सुरः स्वस्य वर्मोपविष्टवान् याज्ञवल्क्योस्तवान् सप्त समक्षं हृदये मुदा सघृणि सूर्य आदित्य स्तपन्नस्वीतारविः कर्मसाक्षी दिनमणिर्मित्रो भानुर्विभुर्हरिः द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य मृत्युं भयं नास्ति स पुत्रो विजयी भवेत् द्वाभ्यां त्रिभिस्त्रिभिर्वः सन्मन्त्रपद्धतिं विज्ञयाष्टाक्षरीमेताम् ओङ्कारादि जपेत्कृति मन्त्रात्मकमिदं वर्म मन्त्रवद्गोपयेत्तथा अमन्दविदुषः पुंसो दातुं तद्धुर्लभं खलु दुर्लभं भक्तिहीनानां सुलभं पुण्यजीविनां यमिदं पठेद्भक्त्या शृणुयाद्वा समाहितः तस्य पुण्यफलं वक्तुं शक्यं वर्षकोटिभिः इत्यादित्यपुराणे उत्तरखण्डे याज्ञवल्क्य विरचितं श्रीसूर्यकवचं सम्पूर्णं स्वर्भुवर्भुरोमितदिग्वमोकः श्रीसूर्यनारायणपरब्रह्मार्पणमस्तु इति श्रीसूर्यकवचं सम्पूर्णम्।